शनैश्चराय नमः अस्य श्रीशनैश्चरमालामन्त्रस्य कास्यपरुषिः अनुष्टुप्छन्दः शनैश्चरो देवता शम्बीजं निं शक्तिः मं कीलकं समस्तपीडापरिहारार्दे शनैश्चरप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं दोर्भिर्धनुर्ध्विषिकचर्मधरं त्रिशूलं भास्वत्किरीटमुकुटोज्वलितेन्द्रनीलं नीलातपत्रकुसुमादिसुगन्धभूषम् रविसुतं प्रणतोऽस्मि नित्यम् ॐ नमो भगवते शिनेश्चराय मन्दगतये सूर्यपुत्राय महाकालाग्निसदृशाय कृशदेहाय गृध्रसनाय नीलरूपाय चतुर्भुजाय त्रिनेत्राय नीलाम्बरधराय नीलमालाविभूषिताय धनुराकारमण्डले प्रतिष्ठिताय काश्यपगोत्रात्मजाय माणिक्यमुक्ताभरणाय छायापुत्राय सकलमहारौद्राय सकलजगद्भयङ्कराय पङ्गुपादाय क्रूररूपाय देवासुरभयङ्कराय सौरये कृष्णवर्णाय स्थूलरोमाय अधोमुखाय नीलभद्रासनाय नीलवर्णारथारूढाय त्रिशूलधराय सर्वजनभयङ्कराय मन्दाय दम् ं नं मं हुं रक्ष रक्ष मम शत्रुन्नाशय नाशय सर्वपीडा नाशय नाशय विषमस्ताशनैश्चरान् सुप्रीणय सुप्रीणय सर्वज्वरान् शमय शमया मोचय मोचया मां रक्ष रक्षा, रक्षा समस्तदुष्टगृहन् भक्षय भक्षय। भ्रामय भ्रामय त्रासय त्रासय बन्धय बन्दया उन्मादयोन्मादय दीपय दीपय तापय तापय सर्वविज्ञान् चिन्धि छिन्धि डाकिनी शाकिनी भूतवेतालयक्षरक्षो गन्धर्वगृहन् ग्रासय ग्रासय भक्षय भक्षया दह दह पच पच हन हन विदारय विदारय ॐ शं णं मं ह्रं फं हुं శనేశ్వరాయ నీలాభ్రవర్ణాయ నీలమేఘలయ సౌరయే నమః ఇది శ్రీ శనేశ్వరమా సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి